श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् एकसप्ततितमः सर्गः। स प्राङ्मुखः राजगृहात् अभिनिर्याय वीर्यवान् ततः सुदामां द्युतिमान् सन्तीर्य अवेक्ष्य नदीं ह्रादिनीं दूरपारां च प्रत्यक्स्रोतः तरङ्गिणीं शतद्रुमतरत् श्रीमान् नदीम् इक्ष्वाकुनन्दनः ऐलधाने नदीं तीर्त्वा प्राप्य च अपरपर्वतान् शिलामाकुर्वतीं तीर्त्वा आग्नेयं शल्यकर्षणम् सत्यसन्धः शुचिः भूत्वा प्रेक्षमाणः शिलावहाम् अभ्यगात् स महाशैलान् वनं चैत्ररथं प्रति सरस्वतीं च गङ्गां च युग्मेन प्रतिपद्य च उत्तरान् वीरमत्स्यानां वारुण्डं प्राविशद्वनं वेगिनीं च कुलिङ्गाख्यां ह्रादिनीं पर्वतावृतां यमुनां प्राप्य सन्तीर्णः बलम् आश्वासयत्तदा शीतीकृत्य च तु गात्राणि क्लान्तान् आश्वास्य वाजिनः तत्र स्नात्वा च पीत्वा च प्रायात् आदाय च उदकं राजपुत्रः महारण्यम् अनभीक्ष्णम् उपसेवितम् भद्रः भद्रेण यानेन मारुतः कमिव अत्यगात् भागीरथीं दुष्प्रतरां स अंशुदाने महानदीम् उपायाद् राघवः तूर्णं प्राग्वटे विश्रुते पुरे स गङ्गां प्राग्वटे तीर्त्वा समायात् कुटिकोष्टिकां सबलः तां च तीर्त्वा अथ समगात् धर्मवर्धनं तोरणं दक्षिणार्धेन जम्बूप्रस्थं समागमत् वरूतं च ययौ रम्यं ग्रामं दशरथात्मजः तत्र रम्ये वने वासं कृत्वा असौ प्राङ्मुखः ययौ उद्यानम् उज्जिहानायाः प्रियका यत्र पादपाः स तांस्तो प्रियकान् प्राप्य श्रीग्रानास्थाय वाजिनः अनुज्ञाप्यात भरतः वाहिनीं त्वरितः ययौ वासं कृत्वा सर्वतीर्थे तीर्त्वा च उत्थानिकां नदीम् अन्या नदीश्च विविधैः पार्वतीयैः तुरङ्गमैः हस्तिपृष्ठकम् आसाद्य कुटिकाम् अपि अवर्तत तथा च नरव्याघ्रः लोहित्ये च कपीवतीम् एकसाले स्थाणुमतीं विनते गोमतीं नदीं कलिङ्गनगरे चापि प्राप्य सालवनं तदा भरतः क्षिप्रमागच्छत् सुपरिश्रान्तवाहनः वनं च समतीत्य आशु शर्वर्याम् अरुणोदये अयोध्यां मनुना राज्ञा निर्मितां स ददर्शः तां पुरीं पुरुषव्याघ्रः सप्तरात्र उषितः पति अयोध्यामग्रतः दृष्ट्वा सारथिं च इदमब्रवीत् एषा न अतिप्रतीता मे पुण्य उद्याना यशस्विनी अयोध्या दृश्यते दूरात् सारथे पाण्डुमृत्तिका यज्विभिः गुणसम्पन्नैः ब्राह्मणैर्वेदपारगैः भूयिष्ठं रुद्धैः आकीर्णा राज ऋषिवरपालिता अयोध्यायां पुरा शब्दः श्रूयते तुमुलो महान् समन्तात् नरनारीणां साथम् अद्य न शृणोमि अहम् उद्यानानि हि सायाह्ने क्रीडित्वा उपरतैः नरैः समन्तात् विप्रदावद्भिः प्रकाशन्ते मम अन्यथा तानि अद्य अनुरुदन्तीव परित्यक्तानि कामिभिः अरण्यभूता इव पुरी सारथे प्रतिभाति मां न हि अत्र यानैः दृश्यन्ते न गजैः न च वाजिभिः निर्यान्तः वा अभियान्तः वा नरमुख्याः यथा पुरा उद्यानानि पुरा भान्ति मत्तप्रमुदितानि च जनानां रति संयोगेषु अत्यन्तगुणवन्ति च तानि एतानि अद्य पश्यामि निरानन्दानि सर्वशः पर्णैः अनुपतं विक्रोशद्भिः इव द्रुमैः न अद्यापि श्रूयते शब्दः मत्तानां मृगपक्षिणां स रक्तां मधुरां वाणीं कलं व्याहरतां बहु चन्दन अगरु सम्पृक्तः धूप सम्मूर्छितः अमलः प्रवाति पवनः श्रीमान् किं नु न अद्य यथा पुरा भेरी मृदङ्गवीणानां कोणसङ्गठित पुनः किम् अद्य शब्दः विरतः सदा अधीनगतिः पुरा अनिष्ठानि च पापानि पश्यामि विविधानि च
तानि अमनोज्ञानि तेन सीदति मे मनः सर्वथा कुशलं सूत दुर्लभं मम बन्धुषु तथा हि असति सम्मोहे हृदयं सीदतीव मे विषण्णः श्रान्तहृदयः त्रस्तः संलुलित इन्द्रियः भरतः प्रविवेश आशु पुरीम् इक्ष्वाकुपालिताम् द्वारेण वैजयन्तेन प्राविशत् श्रान्तवाहनः द्वास्तैः उत्थाय विजयं मुक्तैस्तैः सहितः ययौ स तु अन्येकाग्रहृदयः द्वस्तं प्रत्यर्च्य तं जनं सूतम् अश्वपतेः क्लान्तम् अब्रवीत् तत्र राघवः किमहं त्वरया आनीतः कारणेन विना अनघ अशुभ अशङ्की हृदयं शीलं च पततीव मे श्रुतानु यादृशाः पूर्वं नृपतीनां विनाशने आकारान् तान् अहं सर्वान् इह पश्यामि सारते सम्मार्जनविहीनानि परुषाणि उपलक्षये असंयतकवाटानि श्रीविहीनानि सर्वशः बलिकर्मविहीनानि धूपसम्मोदनेन च अनाशितकुटुम्बानि प्रबाहीन जनानि च अलक्ष्मीकानि पश्यामि कुटुम्बभवनानि अहम् अपेतमाल्यशोभानि असमृष्ट अजिराणि च देवागाराणि शून्यानि न भान्ति इह यथा पुरा देवता अर्चाः प्रविद्धाश्च यज्ञगोष्ठास्तथैव च माल्य आपणेषु राजन्ते न अद्यपण्यानि वा तथा दृश्यन्ते वाणिजो अपि अद्य न यथा पूर्वम् अत्र वै ध्यानसंविघ्नहृदयाः नष्ट व्यापारयन्त्रिताः देव आयतनचैत्येषु दीनाः पक्षिमृगाः तथा मलिनं च अश्नुपूर्ण अक्षं दीनं ध्यानपरं कृशं सस्त्री पुंसं च पश्यामि जनम् उत्कण्ठितं पुरे इत्येवमुक्त्वा भरतः सूतं तं दीनमानसः तानि अनिष्टानि अयोध्यायां प्रेक्ष्य राजगृहं ययौ तां शून्यशृङ्गाटकवेश्मरथ्यां रज अरुणद्वारकवाटयन्त्रां दृष्ट्वा पुरीम् इन्द्रपुरी प्रकाशां दुःखेन सम्पूर्णतरः बभूव पश्यन् मनसः अप्रियाणि यानि अन्यदा न अस्य पुरे बभूवुः अवाक्षिरादीनमना न हृष्टः पितुः महात्मा प्रविवेश वेश्म इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 170तमः सर्गः सीतारामाभ्यां नमः 270तमः सर्गः अपश्यंस्तु ततस्तत्र पितरं पितुरालये जगाम भरतः द्रष्टुं मातरं मातुरालये अनुप्राप्तं तु तं दृष्ट्वा कैकेयी प्रोषितं सुतम् उत्पपात तदा हृष्टा त्यक्त्वा सौवर्णमासनं स प्रविश्य एव धर्मात्मा स्वगृहं श्रीविवर्जितं भरतः प्रेक्ष्य जग्राह जनन्याः चरणौ शुभौ तं मूर्ध्नि समुपाग्राय परिष्वज्य यशस्विनम् अङ्के भरतमारोप्य प्रष्टुं समुपचक्रमे अद्यते कतिचित् रात्र्यः च्युतस्य आर्यकवेश्मनः अपि न अद्वश्रमः शीघ्रं रथेन आपततः तव आर्यकः ते सुकुशली युधाजित् मातुलः तव प्रवासाच्च सुखं पुत्र सर्वं मे वक्तुमर्हसि एवं पृष्टस्तु कैकेय्या प्रियं पार्थिवनन्दनः आचष्ट भरतः सर्वं मात्रे राजीवलोचनः अद्य मे सप्तमी रात्रिः च्युतस्य आर्यकवेश्मनः अम्बायाः कुशली तातः युधाजित् मातुलश्च मे यन्मे धनं च रत्नं च ददौ राजा परन्तपः परिश्रान्तं पदी अभवत् ततो अहं पूर्वमागतः राज्यवाक्यहरैः दूतैः त्वर्यमाणः अहमागतः यद् अहं प्रष्टुमिच्छामि तदम्बा वक्तुमर्हति शून्यो अयं शयनीयः ते पर्यङ्कः हेमभूषितः न च अयम् इक्ष्वाकुजनः प्रहृष्टः प्रतिभाति मे राजा भवति भूयिष्ठम् इह अम्बाया निवेशने तमहं न अद्य पश्यामि द्रष्टुमिच्छन् इह आगतः पितुः गृहीष्ये पादौ च तं मम आख्याहि पृच्छतः अहोस्वित् अम्बा
ज्येष्ठायाः कौसल्याया निवेशने तं प्रत्युवाच कैकेयी प्रियवद्घोरम् अप्रियम् अजानन्तं प्रजानन्ति राज्यलोभेन मोहिता या गतिः सर्वभूतानां तां गतिं ते पिता गतः राजा महात्मा तेजस्वी यायजूकः सतां गतिः तत्श्रुत्वा भरतः वाक्यं धर्म अभिजनवान् शुचिः पपात सहसा भूमौ पितृशोक बल अर्दितः हाहतो अस्मि इति कृपणां दीनं वाचम् उदीरयन् निपपात बाहून् विक्षिप्य वीर्यवान् ततः शोकेन संवीतः पितुर्मरणदुःखितः विललाप महातेजा भ्रान्त आकुलितचेतनः शशिना इव अमलं रात्रौ गगनं तोयद अध्यये तदिदं न विमाति अद्य विहीनं तेन धीमता व्योमा इव शशिना हीनम् अप्शुष्क इव सागरः बाष्पमुत्सृज्य कण्ठेन स्वात्मना परिपीडितः प्रच्छाद्य वदनं श्रीमद् वस्त्रेण जयताम्बरः तम् आर्तं देवसङ्काशं समीक्ष्य पतितं भुवि निकृत्तम् इव सालस्य स्कन्दं परशुना वने माता मातङ्गसङ्काशं चन्द्र अर्क सदृशं सुतम् उत्थापयित्वा शोकार्तं वचनं च इदमब्रवीत् उत्तिष्ठ उत्तिष्ठ किं शेषे राजन् अत्र महायशः त्वद्विदान हि शोचन्ति सन्तः सदसि सम्मताः दानयज्ञाधिकाराः हि शीलश्रुतितपोनुगाः बुद्धिः ते बुद्धिसम्पन्न प्रभा इव अर्कस्य मन्दिरे स रुदित्वा चिरं कालं भूमौ परिविवृत्य च जननी प्रत्युवाच इदं शोकैः बहुभिः आवृतः अभिषेक्ष्यति रामं तु राजा यज्ञं नु रक्ष्यते इति अहं कृतसङ्कल्पः हृष्टः यात्राम् अयासिषं तदिदं हि अन्यथा भूतं वि अवतीर्णं मनो मम पितरं यः न पश्यामि नित्यं प्रियहिते रथम् अम्ब केन अत्यगात राजा व्याधिना मयि अनागते धन्या रामादयः सर्वे यैः पिता संस्कृतः स्वयं नूनं मां महाराजः प्राप्तं जानाति कीर्तिमान् उपजिग्रे तु मां मूर्ध्नि तातः सन्नाम्य सत्वरम् उपजिग्रे तु मां मूर्ध्नि क्वाच पाणिः सुखस्पर्शः तातस्य अक्लिष्टकर्मणः यो हि मां रजसाध्वस्थम् अभीक्ष्णं परिमार्जति यो मे भ्राता पिता बन्धुः यस्य दासोऽस्मि सम्मतः तस्य मां शीघ्रमाख्याहि रामस्य अक्लिष्टकर्मणः पिता हि भवति ज्येष्ठः धर्मम् आर्यस्य जानतः तदा तस्य पादौ ग्रहीष्यामि स हि इदानीं गतिर्मम धर्मविद्धर्मशीलश्च महाभागः दृढव्रतः आर्ये किमब्रवीत् राजा पिता मे सत्यविक्रमः पश्चिमं साधु सन्देशमिच्छामि श्रोतुमात्मनः इति पृष्टा यथा तत्त्वं कैकेयी वाक्यमब्रवीत् रामेति राजा विलपन् हासीतेति लक्ष्मणेति च स महात्मा परं लोकं गतः मतिमताम्बरः इति इमां पश्चिमां वाचं व्याजहार पिता तव कालधर्मं परिक्षिप्तः पाशैरिव महागजः सिद्धार्थाः तु नराः रामम् आगतं सह सीतया लक्ष्मणं च महाबाहुं द्रक्ष्यन्ते पुनरागतं तश्रुत्वा विषसाद एव द्वितीय अप्रियशंसनात् विषण्णवदनः भूत्वा भूयः पप्रच्छ मातरं क्व च इदानीं स धर्मात्मा कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा सीतया च समागतः तथा पृष्टा यथा न्यायम् आख्यातुम् उपचक्रमे माता अस्य युगपद्वाक्यं विप्रियं प्रियं शंसया स हि राजसुतः पुत्र सीचीरवासा महावनं दण्डकान् सह वैदेह्या लक्ष्मण अनुचरः गतः तच्छ्रुत्वा भरतः त्रस्तः भ्रातुश्चारित्रशङ्कया स्वस्य वंशस्य माहात्म्यात् प्रष्टुं समुपचक्रमे कच्चित् न
धनं हृतं रामेण कस्यचित् कच्चित् न आढ्यः दरिद्रः वा तेन अपापः विहिंसितः कच्चित् न परदारान् वा राजपुत्रः अभिमन्यते कस्मात् स दण्डकारण्ये भ्राता रामः विवासितः अतः अस्य चपला माता तत्स्वकर्म यथा तथं तेन एव स्त्रीस्वभावेन व्याकर्तुम् उपचक्रमे एवमुक्त्वा तु कैकेयी भरतेन महात्मना उवाच वचनं हृष्टा वृता पण्डितमानिनी न ब्राह्मणधनं किञ्चित् हृतं रामेण कस्यचित् कश्चित् न आढ्यः दरिद्रः वा तेन अपापः विहिंसितः न रामः परदारान् स चक्षुर्भ्याम् अपि पश्यति मया तु पुत्रः श्रुत्वा एव रामस्य इह अभिषेचनं याचितस्ते पिता राज्यं रामस्य च विवासनं स स्ववृत्तिं समास्ताय पिता ते तत्तथा अकरोत् रामस्तु सह सौमित्रिः प्रेषितः सह सीतया तम् अपश्यन् प्रियं पुत्रन् महीपालः महायशाः पुत्रशोकपरिद्यूनः पञ्चत्वम् उपपेदिवान् त्वया तु इदानीं धर्मज्ञ राज्यत्वम् अवलम्ब्यताम् त्वत्कृते हि मया सर्वम् एवं विधं कृतं मा शोकं मा च संतापं धैर्यमाश्रय पुत्रक त्वदधीना हि नगरी राज्यं च एतत् अनामयम् तत्पुत्र शीघ्रं विधिना विधिज्ञैः वसिष्ठमुख्यैः सहितः द्विजेन्द्रैः संकाल्य राजानम् अधीनसत्त्वम् आत्मानम् उर्व्याम् अभिषेचयस्व। इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 270तमः सर्गः। सीतारामाभ्यां नमः। 370तमः सर्गः। श्रुत्वा च तौ पितुः वृत्तं भ्रातरौ च विवासितौ भरतः दुःखसन्तप्त इदं वचनमब्रवीत् किं नु कार्यं हतस्य इह मम राज्येन शोचतः विहीनस्यात पित्रा च भ्रात्रा पितृसमेन च दुःखे मे दुःखम् अकरोः व्रणे क्षारमिव आददाः राजानं प्रेतभावस्तं कृत्वा रामं च तापसं कुलस्य त्वम् अभावाय कालरात्रिः इव आगता अङ्गारम् उपगुह्य स्म पिता मे न अवबुद्धवान् मृत्युम् आपादितः राजा त्वया मे पापदर्शिनी सुखं परिहृतं मोहात् कुले अस्मिन् कुलपांसिनी त्वां प्राप्य हि पिता मे अद्य सत्यसन्धः महायशाः तीव्रदुःख अभिसन्तप्तः वृत्तः दशरथो नृपः विनाशितः महाराजः पिता मे धर्मवत्सलः कस्मात् प्रव्राजितः रामः कस्मादेव वनं गतः कौसल्या च सुमित्रा च पुत्रशोक अभिपीडिते दुष्करं यदि जीवेतां प्राप्य त्वां जननी मम धनु आर्यः अपि च धर्मात्मा त्वयि वृत्तिम् अनुत्तमा वर्तते गुरुवृत्तिज्ञः यथा मातरि वर्तते तथा ज्येष्ठा हि मे माता कौसल्या दीर्घदर्शिनी त्वयि धर्मं आस्ताय भगिन्यामिव वर्तते तस्याः पुत्रं महात्मानं क्षीरवल्कलवाससं प्रस्थाप्य वनवासाय कथं पापे न शोचसे अपापदर्शिनं शूरं कृत आत्मानं यशस्विनं प्रव्राज क्षीरवसनं किं नु पश्यसि कारणं लुब्धाया विदितः मन्ये न ते अहं राघवं यथा तथा हि अनर्थः राज्यार्थं त्वया आनीतः महा अनयम् अहं हि पुरुषव्याघ्रौ अपश्यन् रामलक्ष्मणौ केन शक्तिप्रभावेण राज्यं रक्षितुम् उत्सहे तं हि नित्यं महाराजः बलवन्तं महौजसम् उपाशितः अभूत् धर्मात्मा मेरुवनं यथा सोऽहं कथं इमं भारं दुर्यसमुद्यतं दम्यः दुरमिव आसाद्य सखेयं केन च ओजसा अथवा मे भवेत् शक्तिः योगैः बुद्धिबलेन वा सकामां न करिष्यामि त्वाम् अहं पुत्रगर्दिनी न मे विकाङ्क्षा जायेत त्यक्तुं त्वां पापनिश्चया यदि रामस्य न अवेक्षा त्वयि स्यात् मातृवत् सदा उत्पन्ना तु कथं बुद्धिः तव इयं पापदर्शिनी साधुचरित्रविभ्रष्टे पूर्वेषां नः विगर्हिता अस्मिन् कुले हि सर्वेषां ज्येष्ठः राज्ये अभिषिच्यते अपरे भ्रातरः तस्मिन् प्रवर्तन्ते समाहिताः न हि मन्ये नृशंसे
त्वं राजधर्मम् अवेक्षसे गतिं वा न विजानासि राजवृत्तस्य शाश्वती सततं राजपुत्रेषु ज्येष्ठः राजाभिषिच्यते राज्ञां एतत् समं तत् स्यात् इक्ष्वाकूणां विशेषतः तेषां धर्म रक्षाणां कुलचारित्रशोभिना अद्य चारित्रशौठीर्यं त्वां प्राप्य विनिवर्तितं तवापि सुमहाभागे जनेन्द्रकुलपूर्वके बुद्धिमोहः कथम् अयं सम्भूतः त्वयि गर्हितः न तु कामं करिष्यामि तव अहं पापनिश्चये यया व्यसनमारब्धं जीवित अन्तकरं मम एष तु इदानीमेव अहम् अप्रियार्थं तव अनघं निवर्तयिष्यामि वनात् भ्रातरं स्वजनप्रियं निवर्तयित्वा रामं च तस्य अहं दीप्ततेजसः दासभूतः भविष्यामि सुस्थितेन अन्तरात्मना इत्येवमुक्त्वा भरतः महात्मा प्रिया इतरैः वाक्यगणैः तुदुन्तां शोकार्दितश्चापि ननादभूयः सिंहः यदा मन्दरकन्दरस्तः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 370तमः सर्गः। सीतारामाभ्यां नमः। 470तमः सर्गः। तां तदा कर्कयित्वा तु मातरं भरतः तदा रोषेण मगताविष्टः पुनरेव अब्रवीत्वचः राज्याद् भ्रंशस्व कैकेयी नृशंसे दुष्टचारिणी परित्यक्तासि धर्मेण मां मृतं रुदती भव किं नु ते अदूषयत् रामः राजा वा वृषधार्मिकः ययोः विनिर्वासश्च त्वत्कृते तुल्यम् आगतौ भ्रूणहत्याम् असि प्राप्ता कुलस्य अस्य विनाशनात् कैकेयी नरकं गच्छ मां च तात सलोकताम् यत्त्वया ईदृशं पापं कृतं घोरेण कर्मणा सर्वलोकप्रियं हित्वा ममापि आपादितं भयं त्वत्कृते मे पिता वृत्तः रामश्च अरण्यमाश्रितः अयशो जीवलोके च त्वया अहं प्रतिपादितः मातृरूपे मम अमित्रे नृशंसे राज्यकामुखे न ते अहम् अभिभाष्यो अस्मि दुर्वृत्ते पतिघातिनी कौसल्या च सुमित्रा च याश्च अन्या मम मातरः दुःखेन महता आविष्टाः त्वां प्राप्य कुलदूषणीं न त्वम् अश्वपतेः कन्या धर्मराजस्य धीमतः राक्षसी तत्र जातासि कुलप्रध्वंसिनी पितुः यत्त्वया धार्मिकः रामः नित्यं सत्यपरायणः वनं प्रस्थापितः वीरः पितापि त्रिदिवं गतः यत्प्रधानासि तत्पापं मयि पित्रा विनाकृते भ्रातृभ्यां च परित्यक्ते सर्वलोकस्य च अप्रिये कौसल्यां धर्मसंयुक्तां वियुक्तां पापनिश्चये कृत्वा किं प्राप्स्यसे हि अद्य लोकं निरयगामिनी किं न अवबुध्यसे क्रूरे नियतं बन्धुसंश्रयं ज्येष्ठं पितृसमं रामं कौसल्याया आत्मसम्भवम् अङ्गप्रत्यङ्गजः पुत्रः हृदयाच्च अभिजायते तस्मात् प्रियतरः मातुः प्रिया एव तु बान्धवाः अन्यदा किल धर्मज्ञा सुरभिः सुरसत्सम्मता वहमानौ ददर्श उर्व्यां पुत्रौ विगतचेतसौ तौ अर्धदिवसं श्रान्तौ दृष्ट्वा पुत्रौ महीतले रुरोधपुत्रशोकेन बाष्पपर्याकुलेक्षणम् अधस्ताद्व्रजतः तस्याः सुरराज्ञः महात्मनः बिन्दवः पतिता गात्रे सूक्ष्माः सुरभिगन्धिनः निरीच्यमाणः तां शक्रः ददर्श सुरभिं स्थिताम् आकाशे विष्ठितां दीनां रुदतीं वृषदुःखितां तां दृष्ट्वा शोकसन्तप्तां वज्रपाणिः यशस्विनीम् इन्द्रः प्राञ्जलिः उद्विग्नः सुरराजः अब्रवीत्वचः भयं क्वचित् न च अस्मासु कुतश्चित् विद्यते महत् कुतो निमित्तः शोकः ते ब्रूहि सर्वहितैषिणी एवमुक्ता तु सुरभिः सुरराजेन धीमता प्रत्युवाच ततो धीरा वाक्यं वाक्यविशारदा शान्तं पापं न वह किञ्चित् कुतश्चित् अमराधिप अहं तु मग्नौ शोचामि स्वपुत्रौ विषमे स्थितौ एतौ दृष्ट्वा कृशौ दीनौ सूर्यरश्मिप्रतापितौ वन्द्यमानौ
बलिवर्धौ कृशकेण दुरात्मना मम कायात् प्रसूतौ हि दुःखितौ भारपीडितौ यौ दृष्ट्वा परितप्ये अहं नास्ति पुत्रसमप्रियः यस्याः पुत्रसहस्रैस्तु कृष्णं व्याप्तमिदं जगत् तां दृष्ट्वा रुदतीं शक्रः न सुतान् मन्यते परम् इन्द्रः हि अश्रुनिपातं तं स्वगात्रे पुण्यगन्धिनी सुरभिं मन्यते दृष्ट्वा भूयसीं तामिह ईश्वरः सम अप्रतिमवृत्तायाः लोकधारणकाम्यया श्रीमत्या गुणमुख्यायाः स्वभावपरिचेष्टया यस्याः पुत्रसहस्राणि सा अपि शोचति कामधुक् किं पुनः या विना रामं कौसल्या वर्तयिष्यति एकपुत्रा च साध्वी च विवत्सा अयं त्वया कृता तस्मात् त्वं सततं दुःखं प्रेत्य च इह च लप्स्यसे अहं तु अपचितिं भ्रातुः पितुश्च सकलाम् इमां वर्धनं यशसश्च अपि करिष्यामि न संशयः आनाय च महाबाहुं कौसलेन्द्रं महाबलं स्वयमेव प्रवेक्ष्यामि वनं मुनिनिषेवितम् न हि अहं पापसङ्कल्पे पापे पापं त्वया कृतं शक्तः धारयितुं पौरैः अश्रुकण्ठैः निरीक्षितः सा त्वम् अग्निं प्रविश वा स्वयं वा विषदण्डकान् रज्जुं बद्ध्वा अथवा कण्ठे न हि ते अन्यत्परायणम् अहमपि अवनीं प्राप्ते रामे सत्यपराक्रमे कृतकृत्यः भविष्यामि विप्रवासितकल्मषः इति नाग इव अरण्ये तोमर अंकुशतोदितः पपातभुवि संक्रुद्धः निःश्वसन् इव पन्नगः संरक्तनेत्रः शिथिल अम्बरस्तथा विदूत सर्वाभरणः परन्तपः बभूव भूमौ पतितः नृपात्मजः शचीपतेः केतुः इव उत्सवक्षये इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 74तमः सर्गः सीतारामाभ्यां नमः। 75तमः सर्गः दीर्घकालात् समुत्थाय सज्ञां लब्ध्वा च वीर्यवान् नेत्राभ्यामश्नुपूर्णाभ्यां दीनम् उद्वीक्ष्य मातरं सः अमात्यमध्ये भरतः जननीम् कुत्सयत् राज्यं न कामये जातु मन्त्रये नापि मातरम् अभिषेकं न जानामि यो अभूत् राज्ञा समीक्षितः विप्रकृष्टे हि अहं देशे शत्रुघ्नसहितः अभवं वनवासं न जानामि रामस्य अहं महात्मनः विवासनं च सौमित्रेः सीतायाश्च यथा अभवत् तथैव क्रोशतः तस्य भरतस्य महात्मनः कौसल्या शब्दमाज्ञाय सुमित्रां च इदमब्रवीत् आगतः क्रूरकार्यायाः कैकेय्याः भरतः सुतः तमहं द्रष्टुमिच्छामि भरतं दीर्घदर्शिनम् एवमुक्त्वा सुमित्रं तां विवर्णवदनाकृशा प्रतस्ते भरतः यत्र वेपमाना विचेतना सथुर राजात्मजश्चापि शत्रुघ्नसहितः तदा प्रतस्ते भरतः येन कौसल्याया निवेशनं ततः शत्रुघ्नभरतौ कौसल्यां प्रेक्ष्य दुःखितौ पर्यषज्वेतां दुःखार्थां पतितां नष्टचेतनां रुदन्तौ रुदती दुःखात् समेत्य आर्या मनस्विनी भरतं प्रत्युवाच इदं कौसल्या वृषदुःखिता इदं ते राज्यकामस्य राज्यं प्राप्तम् अकण्टकं सम्प्राप्तं बत कैकेय्या शीघ्रं क्रूरेण कर्मणा प्रस्ताप्य क्षीरवसनं पुत्रं मे वनवासिनं कैकेयी कं गुणं तत्र पश्यति क्रूरदर्शिनी क्षिप्रं मामपि कैकेयी प्रस्तापयितुमर्हति हिरण्यनाभः यत्र आस्ते सुतो मे सुमहायशाः अथवा स्वयमेव अहं सुमित्रा अनुचरा सुखम् अग्निहोत्रं पुरस्कृत्य प्रस्तास्ये यत्र राघवः कामं वा स्वयमेव अद्य तत्र मां नेतुमर्हसि यत्र असौ पुरुषव्याघ्रः तप्यते मे सुतः तपः इदं हि तव विस्तीर्णं धनधान्यसमाच्छितं
हस्ति अश्वरथसम्पूर्णं राज्यं निर्यातितं तया इत्यादि बहुभिः वाक्यैः क्रूरैः सम्भर्त्सितः अनघः विव्यते भरतः अतीव व्रणे तुद्य इव सूचिना पपातचरणौ तस्याः तदा सम्भ्रान्तचेतनः विलप्य बहुधा असज्ञः लब्धसज्ञः तदा अभवत् एवं विलपमानां तां प्राञ्जलिः भरतः तदा कौसल्यां प्रत्युवाच इदं शोकैः बहुभिः आवृताम् आर्ये कस्मात् अजानन्तं गर्हसे माम् अकल्मषम् विपुलां च मम प्रीतिं स्थितां जानासि राघवे कृतशास्त्रानुगा बुद्धिः मा भूत् तस्य कदाचन सत्यसन्धः सतां श्रेष्ठः यस्य आर्यः अनुमते गतः प्रैष्यां पापीयसां यातु सूर्यं च प्रतिमेघतु हन्तु पादेन गाः सुप्ताः यस्य आर्यः अनुमते गतः कारयित्वा महत्कर्मं भर्ता भृत्यम् अनर्थकम् अधर्मो यो अस्य सो अस्य अस्तु यस्य आर्यः अनुमते गतः परिपालयमानस्य राज्ञः भूतानि पुत्रवत् ततस्तु द्रुह्यतां पापं यस्य आर्यः अनुमते गतः बलि षड्भागमुद्धृत्य नृपस्य रक्षितुः प्रजाः अधर्मः यो अस्य सो अस्य अस्तु यस्य आर्यः अनुमते गतः संश्रुत्य च तपस्विभ्यः सत्रे वै यज्ञदक्षिणां तां च अपलपतां पापं यस्य आर्यः अनुमते गतः हस्ति अश्वरथसंवादे युद्धे शस्त्रसमाकुले मास्म काश्चित् सतां धर्मं यस्य आर्यः अनुमते गतः उपदिष्टं सुसूक्ष्मार्थं शास्त्रं यत्नेन धीमता न नाशयतु दुष्टात्मा यस्य आर्यः अनुमते गतः मा च तं व्यूढबाहुहंसं चन्द्रभास्करतेजसं द्राक्षीत् राज्यस्थम् आसीनं यस्य आर्यः अनुमते गतः पायसं कृसरं छागं वृथा सह अश्नातु निर्गृणः गुरुंश्चापि अवजानातु यस्य आर्यः अनुमते गतः गाश्च स्पृशतु पादेन गुरून् परिवदेत च मित्रे द्रुह्येत सह अत्यर्थं यस्य आर्यः अनुमते गतः विश्वासात् कथितं किञ्चित् परिवादं मित क्वचित् विवृणोतु स दुष्टात्मा यस्य आर्यः अनुमते गतः अकर्ता च अकृतज्ञश्च त्यक्तात्मा निरपत्रपः लोके भवतु विद्विष्टः यस्य आर्यः अनुमते गतः पुत्रैर्दासैश्च भृत्यैश्च स्वगृहे परिवारितः स एकः मृष्टम् अश्नातु यस्य आर्यः अनुमते गतः अप्राप्य सदृशान् दारान् अनपत्यः प्रमीयताम् अनवाप्य क्रियां धर्म्यां यस्य आर्यः अनुमते गतः मामात्मनः सन्ततिं द्राक्षीत् स्वेषु दारेषु दुःखितः आयुः समग्रमप्राप्य यस्य आर्यः अनुमते गतः राजस्त्रीबालवृद्धानां वदे यत् पापमुच्यते भृत्यत्यागे च यत् पापं तत्पापं प्रतिपद्यतां लाक्षया मधुमांसेन लोहेन च विषेण च सदैव बिभ्रियात् भृत्यान् यस्य आर्यः अनुमते गतः संग्रामे समुपोडे च शत्रुपक्षभयङ्करे फलायमानः वद्येत यस्य आर्यः अनुमते गतः कृपालपाणिः पृथिवीम् अटतां क्षीरसंवृतः भिक्षमाणः यथा उन्मत्तः यस्य आर्यः अनुमते गतः मद्यप्रसक्तः भवतु स्त्रीषु अच्छेषु च नित्यशः कामक्रोधाभिभूतश्च यस्य आर्यः अनुमते गतः मा अस्य धर्मे मनः भूयात् अधर्मं स निषेवताम् अपात्रवर्षी भवतु यस्य आर्यः अनुमते गतः सञ्चितानि अस्य वित्तानि विविधानि सहस्रशः दस्युभिः विप्रलुप्यन्तां यस्य आर्यः अनुमते गतः उभे सन्ध्ये शयानस्य यत्पापं परिकल्पते तच्च पापं भवेत् तस्य यस्य आर्यः अनुमते गतः यदि अग्निदायके पापं यत्पापं गुरुतल्पके मित्रद्रोहे च यत्पापं तत्पापं प्रतिपद्यतां देवतानां पितॄणां च माता पित्रोः तथैव च मास्मकार्षीत् स शुश्रूषां यस्य आर्यः अनुमते गतः सतां लोकात् सतां कीर्त्याः संजुष्टात् कर्मणास्तथा
भ्रश्यतु क्षिप्रमध्यैव यस्यार्यः अनुमते गतः अपास्य मातृशुश्रूषाम् अनर्थे सह अवतिष्ठतां दीर्घबाहुः महावक्षा यस्यार्यः अनुमते गतः बहुभृत्यः दरिद्रश्च ज्वर रोगसमन्वितः समायात् सततं क्लेशं यस्यार्यः अनुमते गतः आशंसमानानां दीनानाम् ऊर्ध्वचक्षुषाम् अर्तिनां विततां कुर्यात् यस्यार्यः अनुमते गतः मायया रमतां नित्यं पुरुषः पिशुनः अशुचिः राज्ञः भीतस्तु अधर्मात्मा यस्यार्यः अनुमते गतः ऋतुस्नातां सतीं भार्यां ऋतुकाल अनुरोधिनी अतिवर्तेत दुष्टात्मा यस्यार्यः अनुमते गतः विप्रलुप्तप्रजातस्य दुष्कृतं ब्राह्मणस्य यत् तदेतत् प्रतिपद्येत यस्यार्यः अनुमते गतः ब्राह्मणाय उद्यतां पूजां विहन्तु कलुष इन्द्रियः बलवत्सां च गां दोग्धुः यस्यार्यः अनुमते गतः धर्मदारान् परित्यज्य परदारान् सेवतां त्यक्तधर्मः अतिमूढः यस्यार्यः अनुमते गतः पानीयदूषके पापं तथैव विषदायके यत्तदेकः स लभतां यस्यार्यः अनुमते गतः तृषार्तं सति पानीये विप्रलम्बेन योजयन् यत्पापं लभते तत्स्यात् यस्यार्यः अनुमते गतः भक्त्या विवदमानेषु मार्गमाश्रित्य पश्यतः तेन पापेन युज्येत यस्यार्यः अनुमते गतः एवमाश्वासयन्नेव दुःखार्तः अनुपपातः विहीनां पतिपुत्राभ्यां कौसल्यां पार्थिवात्मजः तदा तं शपथैः कष्टैः शपमानम् अचेतनं भरतं शोकसन्तप्तं कौसल्या वाक्यमब्रवीत् मम दुःखम् इदं पुत्रभूयः समुपजायते शपथैः शपमानः हि प्राणान् उपरुणत्सि मे तिष्ठया न चलितः धर्मात् आत्मा ते सकलक्षणः वत्स सत्यप्रतिज्ञः हि सतां लोकान् अवाप्स्यसि इत्युक्त्वा च अङ्कमानीय भरतं भ्रातृवत्सलं परिष्वज्य महाबाहुं रुरोध वृषदुःखिता एवं विलपमानस्य दुःखार्तस्य महात्मनः मोहाच्च शोकसंरम्भात् बभूव लुलितं मनः लालप्यमानस्य विचेतनस्य प्रणष्टबुद्धेः पतितस्य भूमौ मुहुर्मुहुः निःश्वसतः च दीर्घं सा तस्य शोकेन जगामरात्रिः इतिहासे श्रीमद् रामायणे वाल्मीकिआदिकाव्ये अयोध्याकाण्डे 75तमः सर्गः सीतारामाभ्यां नमः। षट्सप्ततितमः सर्गः तमेवं शोकसन्तप्तं भरतं कैकेयीसुतम् उवाच वदतां श्रेष्ठः वसिष्ठः श्रेष्ठवाग्ऋषिः अलं शोकेन भद्रं ते राजपुत्रमहायशः प्राप्तकालं नरपतेः कुरु संयानम् उत्तमं वसिष्ठस्य वच श्रुत्वा भरतः धरणीं गतः प्रेतकृत्यानि सर्वाणि कारयामास धर्मवित् उद्धृत्य तैलसंसेकात् स तु भूमौ निवेशितम् आपीतवर्णवदनं प्रसुप्तम् इव भूमिपं संवेशशयने च अग्रये नानारत्नपरिष्कृते ततो दशरथं पुत्रः विललाप सुदुःखितः किं ते व्यवसितं राजन् प्रउषिते मयि अनागते विवास्य रामं धर्मज्ञं लक्ष्मणं च महाबलं क्वायास्यसि महाराज हित्वा इमं दुःखितं जनं हीनं पुरुषसिंहेन रामेण अक्लिष्टकर्मणा योगक्षेमं तु ते अव्यग्रं को अस्मिन् कल्पयिता पुरे कयि प्रयाते स्वः तात रामे च वनमाश्रिते विधवा पृथ्वीराजन् त्वया हीना न राजते हीनचन्द्रेव रजनी नगरी प्रतिभाति माम् एवं विलपमानं तं भरतं दीनमानसम् अब्रवीद्वचनं भूयः वसिष्ठः तु महामुनिः प्रेतकार्याणि यानि अस्य कर्तव्यानि विशाम्पतेः तानि अव्यग्रं महाबाहो क्रियताम् अविचारितं तथा इति भरतः वाक्यं वसिष्ठस्य अभिपूज्य तत् ऋत्विक्पुरोहित आचार्यान् त्वरयामास सर्वशः ये तु अग्रयः नरेन्द्रस्य अग्र्यागारात् बहिष्कृताः ऋत्विग्भिः याजकैश्चैव ते हूयन्ते यथाविधि शिविकायाम् अथ आरोप्य राजानं गतचेतनं बाष्पकण्ठा विमनसः तम् ऊचुः परिचारकाः हिरण्यं च सुवर्णं च वासांसि विविधानि च
प्रकिरन्तः जनाः मार्गे नृपतेः अग्रतो ययुः चन्दन अगरो निर्यासान् सरलं पद्मकं तथा देवदारूणि सा च आहृत्य क्षेपयन्ति तथा अपरे गन्धान् उच्च अवचांश्च अन्यां तत्र गत्वा अथ भूमिपं तत्र संवेशयामासुः चितां मध्ये तं ऋत्विजः तदा हुताशनं हुत्वा जेपुः तस्य तद् ऋद्विजः जगुश्च ते यथाशास्त्रं तत्र सामानि सामगाः शिबिकाभिश्च यानैश्च यथार्हं तस्य योषितः नगरात् निर्ययुः तत्र वृद्धैः परिवृताः तथा प्रसव्यं चापि तं चक्रुः ऋत्विजः अग्निचितं नृपम् स्त्रियश्च शोकसन्तप्ताः कौसल्या प्रमुखाः तदा क्रौञ्चीनामिव नारीणां निनादः तत्र शुश्रुवे आर्तानां करुणं काले क्रोशन्तीनां सहस्रशः ततो रुदन्त्यः विवशा विलप्य च पुनः पुनः यानेभ्यः सरयूतीरम् अवतेरुः नृपाङ्गनाः कृत्वा उदकं तभरतेन सार्धं नृपाङ्गनाः मन्त्रिपुरोहिताश्च पुरं प्रविश्य अश्रुपरीतनेत्राः भूमौ दश अहं वि अनयन्त दुःखम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 67तमः सर्गः। सीतारामाभ्यां नमः। 77तमः सर्गः। ततो दशाहे अधिगते कृतशौचः नृपात्मजः 12 अग्निसम्प्राप्ते श्राद्धकर्माणि अकारयत् ब्राह्मणेभ्यः धनं रत्नं ददौ अन्नं च पुष्कलं वासांसि च महार्घाणि रत्नानि विविधानि च वास्तिकं बहु शुक्लं च गाश्चापि बहुशः तदा दासांश्च यानानि भीष्मानि सुमहन्ति च ब्राह्मणेभ्यः ददौ पुत्रः राज्ञः तस्य ऊर्ध्वदेहिकं ततः प्रभातसमये दिवसे च त्रयोदशे विललाप महाबाहुः भरतः शोकमूर्छितः शब्द अपिहितकण्ठश्च शब्द आपिहितकण्ठश्च शोधनार्थम् उपागतः चितामूले पितुर्वाक्यम् इदमाह सुदुःखितः तात यस्मिन् निसृष्टोऽहं त्वया भ्रातरि राघवे तस्मिन् वनं प्रव्रजिते शून्ये त्यक्तो अस्मि अहं त्वया यस्याः गतिनाथा अनाथायाः पुत्रः प्रव्राजितः वनं ताम् अम्बां तात कौसल्यां त्यक्त्वा त्वं क्व गतः नृप दृष्ट्वा भस्म अरुणं तच्च दग्ध अस्ति स्थानमण्डलं पितुः शरीरनिर्वाणं निष्ठनन् विषसादः स तु दृष्ट्वा रुदन् दीनः पपातधरणीतले उत्थाप्यमानः शक्रस्य यन्त्रध्वज इव उच्छ्रितः अभिपेदुः ततः सर्वे तस्य अमात्याः शुचिव्रतम् अन्तकाले निपतितं ययातिं ऋषयः यथा शत्रुघ्नश्चापि भरतं दृष्ट्वा शोकपरिप्लुतं विसज्ञः न्यपतद्भूमौ भूमिपालम् अनुस्मरन् उन्मत्त इव निश्चिन्तः विललापसुदुःखितः स्मृत्वा पितुः गुण अङ्गानि तानि यत् तदा मन्तरा प्रभवः तीव्रः कैकेयी ग्राहसङ्कुलः वरदानमयः अक्षोभ्यः अमज्जयत् शोकसागरः सुकुमारं च बालं च सततं लालितं त्वया क्वतात भरतं हित्वा विलपन्तं गतो भवान् ननु भोज्येषु पानेषु वस्त्रेषु आभरणेषु च प्रवारयति सर्वान्नः तन्न को अद्य करिष्यति अवधारणकाले तु पृथिवी न अवदीर्यते विहीना या त्वया राज्ञा धर्मज्ञेन महात्मना पितरे स्वर्गमापन्ने रामे च अरण्यमाश्रिते किं मे जीवितसामर्थ्यं प्रवेक्ष्यामि हुताशनं हीनः भ्रात्रा च पित्रा च शून्यमिश्वाकुपालिताम् अयोध्यां न प्रवेक्ष्यामि तपोवनं तयोः विलपितं श्रुत्वा व्यसनं चापि अवेक्ष्य तत् वृषम् आर्ततरा भूयः सर्व एव अनुगामिनः ततो विषण्णौ श्रान्तौ च शत्रुघ्नभरतौ उभौ धरायां स्म व्यचेष्टेताम् भग्नशृङ्गौ इव ऋषभौ ततः प्रकृतिमान् वैद्यः पितुः येषां पुरोहितः वसिष्ठः भरतं वाक्यम् उत्थाप्य तमुवाचः त्रयोदशो अयं दिवसः पितुर्वृत्तस्य ते विभो स अवशेष अस्ति निचये किमिह त्वं विलम्बसे त्रीणि द्वन्द्वानि भूतेषु प्रवृत्तानि अविशेषतः तेषु च
अपरिहार्येषु नैवं भवितुमर्हसि। सुमन्त्रश्चापि शत्रुघ्नम् उत्थाप्य अभिप्रसाद्य च श्रावयामास तत्त्वज्ञः सर्वभूतभवौ उत्थितौ तौ नरव्याघ्रौ प्रकाशे ते यशस्विनौ वर्ष आतप परिग्लानौ पृथक् इन्द्रध्वजौ इव अश्रूणि मृदन्थौ रक्ताक्षौ दीनभाषिणौ अमात्याः त्वरयन्ति स्म तनयौ च अपराः क्रियाः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे सप्तसप्ततितमः सर्गः। सीतारामाभ्यां नमः। अष्टसप्ततितमः सर्गः। अथ यात्रां समीहन्तं शत्रुघ्नः लक्ष्मणानुजः भरतं शोकसन्तप्तं इदं वचनमब्रवीत्। गतिर्हि यः सर्वभूतानां दुःखे किं पुनरात्मनः स रामः सत्त्वसम्पन्नः स्त्रिया प्रव्राजितः वनं बलवान् वीर्यसम्पन्नः लक्ष्मणः नामयो अपि असौ किं न मोचयते रामं कृत्वापि पितृनिग्रहं पूर्वमेव तु विग्राह्यः समवेक्ष्य नय अनयौ उत्पतं च समारूढः नार्या राजावशङ्गतः इति सम्भाषमाणे तु शत्रुघ्ने लक्ष्मण अनुजे प्राग्द्वारे अभूतदा कुब्जा सर्वाभरणभूषिता लिप्ता चन्दनसारेण राजवस्त्राणि बिभ्रति विविधैः तैः भूषणैश्च विभूषिता मेखलादामभिश्च चित्रैः अन्यैश्च वरभूषणैः बभासे बहुभिः बद्धा रज्जुबद्धेव वानरी तां समीक्ष्य तदा ध्वस्तः भृशं पापस्य कारिणी गृहीत्वा अकरुणं कुब्जां शत्रुघ्नाय निवेदयत् यस्याः कृते वने रामः न्यस्तदेहश्च वप्पिता सा इयं पापानृशंसा स तस्याः कुरु यथामति। शत्रुघ्नश्च तदाज्ञाय वचनं वृषदुःखितः अन्तःप्रचरान् सर्वान् इत्युवाच धृतव्रतः तीव्रमुत्पादितं दुःखं भ्रातॄणामेततापितुः यथा सा इयं नृशंसस्य कर्मणा फलमनु अश्नुताम् एवमुक्त्वा च तेन आशु सखी जनसमावृता गृहीता बलवत्कुब्जा सा तद्गृहम् अनादयत्। ततः सुभृशसन्तप्तः त्वरया सर्वसखीजनः क्रुद्धम् आज्ञाय शत्रुघ्नं व्यपलायत सर्वशः अमन्त्रयत कृष्णश्च तस्याः सर्वः सखीजनः यथा अयं समुपक्रान्तः निःशेषं न करिष्यति स अनुक्रोशां वदान्यां च धर्मज्ञां च यशस्विनी कौसल्यां शरणं यामः साहीनः अस्ति ध्रुवागतिः स च रोषेण संवीतः शत्रुघ्नः शत्रुशासनः विचकश्च तदा कुब्जां क्रोशन्ति पृथिवीतले तस्यां हि आकृष्यमाणायाम् अन्तरायां ततस्ततः चित्रं बहुविधं भाण्डं पृथिव्यां तद्व्यशीर्यथ तेन भाण्डेन विस्तीर्णं श्रीमद्राजनिवेशनम् अशोभत तथा भूयः शारदं गगनं यथा स बली बलवत्क्रोधा गृहीत्वा पुरुषर्षभः कैकेयीम् अभिनिबर्त्स्य बभाषे परुषं वचः तैः वाक्यैः परुषैः दुःखैः कैकेयी वृषदुःखिता शत्रुघ्न भयसन्त्रस्ता पुत्रं शरणमागता तं प्रेक्ष्य भरतः क्रुद्धं शत्रुघ्नम् इदमब्रवीत् अवध्याः सर्वभूतानां प्रमदाः क्षम्यतामिति हन्यामहम् इमां पापां कैकेयीं दुष्टचारिणी यदि मां धार्मिकः रामः न असूयेत मातृघातकम् इमामपि हतां कुब्जां यदि जानाति राघवः त्वां च मां चैव धर्मात्मा न अभिभाषिष्यते ध्रुवं भरतस्य वच श्रुत्वा शत्रुघ्नः लक्ष्मणानुजः न्यवर्तत ततो दोषा तामुमोच च मूर्छतां सा पादमूले कैकेय्यामन्तरा निपपातः निःश्वसन्ति सुदुःखार्तां कृपणं विललापः शत्रुघ्नविक्षेप विमूढसज्ञां समेच्य कुब्जां भरतस्य माता शनैः समाश्वासयत् आर्तरूपां क्रौञ्चीं विलग्नाम् इव वीक्षमाणाम्। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे अष्टसप्ततितमः सर्गः। सीतारामाभ्यां नमः। एकोनशीतितमः सर्गः। ततः प्रभातसमये दिवसे अथ चतुर्दशे समेते राजकर्तारः भरतं वाक्यमब्रुवन् गतः दशरथः स्वर्गं यो नः गुरुतरः गुरुः रामं प्रव्राज्य वैज्येष्ठं लक्ष्मणं च महाबलं त्वम् अद्य भवानः राजा राजपुत्रः महायशः सङ्गत्या न अपराध्नोति
राज्यमेतत् अनायकम् अभिषेचनिकं सर्वम् इदमाधाय राघव प्रतीक्षते त्वां स्वजनः श्रेण्यश्च नृपात्मज राज्यं गृहाण भरत पितृपैतामहं ध्रुवम् अभिषेचय च आत्मानं पाहि च अस्मान् नरर्षभ अभिषेचनिकं भाण्डं कृत्वा सर्वं प्रदक्षिणं भरतः तं जनं सर्वं प्रत्युवाच धृतव्रतः ज्येष्ठस्य राजता नित्यम् उचिता हि कुलस्य नः न एवं भवन्तः मां वक्तुमर्हन्ति कुशला जनाः रामः पूर्वः हि नः भ्राता भविष्यति महीपतिः अहं तु अरण्ये वत्स्यामि वर्षाणि नवपञ्च च युज्यता महती सेना चतुरङ्गमहाबलाः आनयिष्यामि अहं ज्येष्ठं भ्रातरं राघवं वनात् अभिषेचनिकं चैव सर्वमेतदुपस्कृतं पुरस्कृत्य गमिष्यामि रामहेतोः वनं प्रति तत्रैव तं नरव्याघ्रम् अभिषिच्य पुरस्कृतम् आनयिष्यामि वैरामं हव्यवाहम् इव अध्वरात् न स कामां करिष्यामि स्वामिः मां मातृगन्धिनीम् वने वत्स्यामि अहं दुर्गे रामः राजा भविष्यति क्रियतां शिल्पिभिः पन्थाः समानि विषमानि च रक्षिणश्च अनुसंयान्तु पति दुर्गविचारकाः एवं सम्भाषमाणं तं रामहेतोः नृपात्मजं प्रत्युवाच जनकः सर्वः श्रीमद्वाक्यम् अनुत्तमम् एवं ते भाषमाणस्य पद्माश्रीः उपतिष्ठतां यः त्वं ज्येष्ठे नृपसुते पृथिवीं दातुमिच्छसि अनुत्तमं तद्वचनं नृपात्मजः प्रभाषितं संश्रवणे निशम्य च प्रकर्षजाः तं प्रति बाष्पबिन्दवः निपेतुः आर्य आनननेत्रसम्भवाः ऊचुस्ते वचनमिदं निशम्य हृष्टाः स अमात्याः स परिषदः वियातशोकाः पन्तानं नरवरभक्तिमान् जनश्च व्यादिष्टः तव वचनात् च शिल्पिवर्गः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 19 सर्गः सीतारामाभ्यां नमः 19 सर्गः अथ भूमिप्रदेशज्ञाः सूत्रकर्मविशारदाः स्वकर्म अभिरताः शूराः कनकयन्त्रकाः तथा कर्मान्तिकाः स्थपतयः पुरुषा यन्त्रकोविदाः तथा वर्धकयश्चैव मार्गिणः वृक्षतक्षकाः सूपकाराः सुधाकारा वंशचर्मकृतस्तथा समर्थाः ये च द्रष्टारः पुरतश्च प्रतस्थिरे सतो हर्षातमुद्देशं जनौगः विपुलः प्रयान् अशोभत महावेगः सागरस्यैव पर्वणि ते स्ववारं समास्ताय वर्त्मकर्मणि कोविदाः करणैः विविध उपेतैः पुरस्तात् सम्प्रतस्थिरे लतावल्लीश्च गुल्मांश्च स्थाणु अनश्मन एव च लतावल्लीश्च गुल्मांस्तस्थाणून् अश्मन एव च जनाः ते चक्रिरे मार्गं चिन्तन्तः विविधान् द्रुमान् अवृक्षेषु च देशेषु केचित् वृक्षान् आरोपयन् केचित् कुठारैः टङ्कैश्च दात्रैश्चिन्दन् क्वचित् अपरे वीरणस्तम्भान् बलिनः बलवत्तराः विदमन्ति स्म दुर्गाणि स्थलानि च ततस्ततः अपरे अपूरयन् कूपान् पांसुभिः शुभ्रम् आयतम् निम्नभागांस्तथा एव आशु समांश्चक्रुः समन्ततः बबन्धुः बन्धनीयांश्च क्षोध्यान् संचुक्षुदस्तदा विबिदुः भेदनीयांश्च तांस्तान् देशान् नराः तदा अचिरेण तु कालेन परिवाहान् बहुदकान् चक्रुः बहुविध आकारान् सागरप्रतिमान् बहून् निर्जलेषु च देशेषु खानयामासु उत्तमान् उदपानान् बहुविधान् वेदिका परिमण्डितान् ससुधा कुट्टिमत्तलः
प्रपुष्पितमहीरुहः मत्त उद्गुष्टद्विजगणः पताकाभिः अलङ्कृतः चन्दन उदकसंसिक्तः नानाकुसुमभूषितः बहु अशोभत सेनायाः पन्तासुरपथोपमः आज्ञप्य अथ यथा आज्ञप्ति युक्ताः ते अधिकृता नराः रमणीयेषु देशेषु बहु स्वादुफलेषु च यो निवेशः तु अभिप्रेतः भरतस्य महात्मनः भूयः तं शोभयामासुः भूषाभिः भूषणोपमं नक्षत्रेषु प्रशस्तेषु मुहूर्तेषु च तद्विदः निवेशान् स्थापयामासुः भरतस्य महात्मनः बहुपांसु च याश्चापि परिकाः परिवारिताः तत्र इन्द्रनीलप्रतिमाः प्रतोळीवरशोभिताः प्रासादमाला संयुक्ताः सौदाप्राकारसंवृताः पताकाशोभिताः सर्वे सुनिर्मितमहापथाः विसर्पद्भिः इव आकाशे विटङ्क अग्रविमानकैः समुच्छ्रितैः निवेशाः ते बभूः शक्रपुरोपमाः जाह्नवीं तु समासाद्य विविधद्रुमकाननां शीतल अमलपानीयां महामीनसमाकुलां सचन्द्रतारागणमण्डितं यथा नभः छपायाम् अमलं विराजते नरेन्द्रमार्गः स तदा विराजत क्रमेण रम्यः शुभशिल्पि निर्मितः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 80तमः सर्गः। सीतारामाभ्यां नमः।